ओम वस्त्रं समर्पयामि श्रीफलसाय नमः। ओम वस्त्रं समर्पयामि श्रीफलसाय नमः। ओम वस्त्रं समर्पयामि श्रीकलसाय नमः। ओम वस्त्रं समर्पयामि श्रीकलसाय नमः। ଏ ପତାକାଟା ନା ଏ କ'ଣ ପାଇଁ ପୂଜା ହେଉଛି? ଏକ ଜାଗାର ପ୍ରୋବ୍ଲେମ୍ ଅଛି। ଜାଗା ଅସୁବିଧା ପାଇଁକା ନା? ଜାଗା ଅସୁବିଧା ପାଇଁ ପଇସା ପତ୍ର ଆସୁନି। ଓଡ଼ିଆଙ୍କର ଏଇ ଜାଗାରେ ଚଳପ୍ରଚଳ ଯୋଗୁଁ। ମାନେ ତମ କହିବା କଥା ଅଲଗା ଭୂତ ପ୍ରେତଙ୍କର ଇଏ ସ୍ପିରିଟ୍ ଅଛି। ହଉ। ओम वस्त्रं समर्पयामि श्री पंचमुख हनुमत नमः। ओम वस्त्रं समर्पयामि श्री पंचमुख हनुमत नमः। ओम वस्त्रं समर्पयामि श्री पंचमुख हनुमत नमः। ओम गन्धं समर्पयामि श्री हनुमत नमः। ओम पुष्पं समर्पयामि श्री हनुमत नमः। ओम धूपं समर्पयामि श्री हनुमत नमः। ओम दीपं समर्पयामि श्री हनुमत नमः। ओम नैवेद्यं समर्पयामि श्री हनुमत नमः। ओम जलं समर्पयामि श्री हनुमत नमः। श्री हनुमत नमः। श्री हनुमत नमः। ओम गन्धं समर्पयामि श्री हनुमत नमः। ओम पुष्पं समर्पयामि श्री हनुमत नमः। ओम धूपं समर्पयामि श्री हनुमत नमः। ओम दीपं समर्पयामि श्री हनुमत नमः। ओम नैवेद्यं समर्पयामि श्री हनुमत नमः। ओम जलं समर्पयामि श्री हनुमत नमः। श्री हनुमत नमः। श्री हनुमत नमः। ओम धूपं समर्पयामि श्री जय बाटं महावीराय नमः। ओम पुष्पं समर्पयामि श्री जय बाटं महावीराय नमः। ओम गन्धं समर्पयामि श्री जय बाटं महावीराय नमः। ओम दीपं समर्पयामि श्री जय बाटं महावीराय नमः। ओम नैवेद्यं समर्पयामि श्री जय बाटं महावीराय।